मित्राणि नमस्कारः। नवमीकक्ष्यायाः मणिका इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं प्रथमं पाठं पठिष्यामः। पाठस्य नाम अस्ति तत् त्वम् असि। पाठस्य आरम्भे एकः संवादः अस्ति। तं संवादम् अधुना शृण्मः। आदौ उमेशः वदति। रमे, पश्य एतत् चित्रम्। कः एषः वृक्षः? अयं तु वटवृक्षः प्रतीयते। किं न पश्यसि? अस्य दीर्घाः शाखाः पृथ्वीं स्पृशन्ति। आम्, पश्यामि। वट एव अयम्। परन्तु कोऽयं ऋषिः, बालकः च? आचार्या आगच्छति, तामेव पृच्छामः। आचार्ये, कोऽयं ऋषिः? पाठं पठित्वा ज्ञास्यामः। आचार्ये, कुतः गृहीतः एषः पाठः? छान्दोग्य उपनिषदः। आचार्ये, उपनिषत् किं भवति? उपनिषदः नाम ते ग्रन्थाः, येषु अमूल्यम् आत्मज्ञानम् उपदिष्टम्। एवम्, अतीव उत्सुकाः वयम् एतं पाठं पठितुम्। मित्राणि, इदं चित्रं पश्यन्तु। चित्रे किं किम् अस्ति? चित्रे वृक्षः अस्ति, एकः ऋषिः अस्ति, एकः बालकः अपि अस्ति। वृक्षस्य दीर्घाः शाखाः पृथिवीं स्पृशन्ति। कः एषः वृक्षः? एषः वटवृक्षः। ऋषेः नाम आरुणिः। बालकस्य च नाम श्वेतकेतुः। श्वेतकेतुः ऋषेः आरुणेः पुत्रः अस्ति। मित्राणि, अस्माकं भारतस्य ज्ञानराशिः वेदे अस्ति। 4 वेदाः सन्ति। ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति। उपनिषद् वेदानां सारः एव। उपनिषदः अनेकाः सन्ति। तत्र 10 उपनिषदः प्रसिद्धाः सन्ति। ते च कठोपनिषत्, केनोपनिषत्, ईशावास्योपनिषत्, छान्दोग्योपनिषत्, मुण्डकोपनिषत्, माण्डूक्योपनिषत्, बृहदारण्यकोपनिषत्, प्रश्नोपनिषत्, ऐतरेयोपनिषत्, तैत्तिरीयोपनिषत् इति। तत्त्वमसि इति कथा छान्दोग्योपनिषदि अस्ति। अधुना कथां शृण्मः। प्रथमः पाठः। तत् त्वम् असि। महर्षेः आरुणेः पुत्रः श्वेतकेतुः आसीत्। 12 वर्षीयं तं पुत्रं पिता आरुणिः उवाच। हे श्वेतकेतो, गुरुं प्रति गच्छ अध्ययनार्थम्, यतः सौम्या अस्मत्कुलीनः अनधीत्य न भवति इति। सः पुत्रः आचार्यम् उपेत्य यावत् 24 वर्षः अभवत् तावत् सः सर्वान् वेदान् सार्थान् अधीत्य पितुः सकाशम् आगच्छत्। सः च सर्वश्रेष्ठः अहम् इति मन्यमानः उद्धतस्वभावः अभवत्। एवं भूतं पुत्रं दृष्ट्वा पिता उवाच। हे श्वेतकेतो, कः ते उपाध्यायात् अतिशयः प्राप्तः, येन त्वं कुलाननुरूपम् उद्धतः असि? जानासि किम्?
तत् येन श्रुतेन अन्यत् अश्रुतम् अपि श्रुतं भवति। अमतं मतम् अविज्ञातं च विज्ञातं भवति इति। एतत् अद्भुतं प्रश्नं श्रुत्वा पृच्छति, कथम् इति। इत्युक्तः पिता अधोलिखितदृष्टान्तेन तत्त्वज्ञानं प्रतिपादयति। श्वेतकेतो न्यग्रोधफलम् आहर। इदं भगवन् अत्र किं पश्यसि? अणुतराणि इमानि बीजानि। एषु एकं बीजं भिन्धि। भिन्नम्। अत्र किं पश्यसि? न किञ्चन भगवन्। इदं श्रुत्वा पिता पुत्रम् उवाच, हे सौम्य, पश्य, अत्र वटबीजे एव महान् स्थूलः शाखादिमान् न्यग्रोधः वटः उत्पन्नः सन्तिष्ठति। एवम् अणिम्नः स्थूलं जगत् उद्भवति। विश्वसिहि हे सौम्य, स एव आत्मा, तत् एव सत्, तत् त्वम् असि। मित्राणि, अधुना पाठस्य विवरणं पश्यामः। प्रथमं वाक्यम् अस्ति, महर्षेः आरुणेः पुत्रः श्वेतकेतुः आसीत्। एकः महर्षिः आसीत्, तस्य नाम आरुणिः आसीत्। तस्य एकः पुत्रः आसीत्, पुत्रस्य नाम श्वेतकेतुः आसीत्। अधुना शब्दार्थान् पश्यन्तु। महर्षेः इत्युक्ते महामुनेः। महर्षि इति इकारान्तपुल्लिङ्गशब्दस्य षष्ठीविभक्तेः एकवचनस्य रूपं महर्षेः इति भवति। आरुणेः इत्यत्र आरुणि इति इकारान्तपुल्लिङ्गशब्दस्य षष्ठीविभक्तेः एकवचनरूपम् अस्ति। अग्रिमं वाक्यं पश्यन्तु। 12 वर्षीयं तं पुत्रं पिता आरुणिः उवाच। श्वेतकेतुः आरुणिः 12 वर्षीयः पुत्रः आसीत्। आरुणिः तं पुत्रम् उवाच। उवाच इति वच् धातोः लिट्लकारस्य प्रथमपुरुषस्य एकवचनरूपम् अस्ति। उवाच अर्थात् अवदत् अथवा उक्तवान् इति। पिता आरुणिः कम् उवाच? पिता आरुणिः पुत्रम् उवाच। पुत्रः कति वर्षीयः आसीत्? पुत्रः 12 वर्षीयः आसीत्। पश्यन्तु अत्र पुत्रम् इति विशेष्यपदम् अस्ति। 12 वर्षीयं तम् इति पदद्वयमपि पुत्रम् इति पदस्य विशेषणपदम् अस्ति। सः महर्षिः किमवदत् इति अधुना पश्यामः। हे श्वेतकेतो, गुरुं प्रति गच्छ अध्ययनार्थम्, यतः सौम्य अस्मत्कुलीनः अनधीत्य न भवति इति। मित्राणि, अधुना अस्य वाक्यस्य शब्दार्थान् पश्यामः। हे श्वेतकेतो इति श्वेतकेतु इति शब्दस्य सम्बोधनपदम् अस्ति। पिता तं वदति गच्छ इति। कुत्र गच्छ? गुरुं प्रति गच्छ। किमर्थं गच्छ? अध्ययनार्थं गच्छ। गच्छ इत्यत्र गम् धातुः, लोट्लकारः, मध्यमपुरुषः, एकवचनम् अस्ति। अध्ययनार्थम् अर्थात् अध्ययनाय अथवा अध्ययनं कर्तुम्। यतः इत्युक्ते यतोहि, क्योंकि
इति हिन्द्यर्थः। सौम्य इति सम्बोधनपदं श्वेतकेतोः कृते प्रयुक्तम्। सौम्यः अर्थात् सुशीलः अथवा मृदुलस्वभावयुक्तः। अस्मत्कुलीनः इत्यत्र अकारान्तपुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनरूपम् अस्ति। अस्माकं कुले उत्पन्नः इत्यर्थः। अनधीत्य इत्यत्र न अधीत्य इति विग्रहः वर्तते। अधि इति उपसर्गः, इ धातुः, ल्यप्रत्ययः वर्तते, अर्थात् न अधीत्य। विना पठे इति हिन्द्यर्थः। तदा पुत्रः किमकरोत् इति पश्यामः। सः पुत्रः आचार्यम् उपेत्य यावत् 24 वर्षः अभवत् तावत् सः सर्वान् वेदान् सार्थान् अधीत्य पितुः सकाशम् आगच्छत्। आरुणेः पुत्रः श्वेतकेतुः आचार्यस्य समीपं गतवान्। गमनसमये सः 12 वर्षीयः आसीत्। गुरुकुले सः 12 वर्षपर्यन्तम् अध्ययनम् अकरोत्। यदा तस्य अध्ययनं समाप्तं तदा सः 24 वर्षीयः अभवत्। सः सर्वान् वेदान् अधीतवान् इति अस्य भावार्थः। मित्राणि, अधुना शब्दार्थान् पश्यामः। उपेत्य इत्यत्र उप इति उपसर्गः, इ धातुः, ल्यप्रत्ययः च वर्तते। समीपं गत्वा इत्यर्थः। 24 वर्षः इति श्वेतकेतोः विशेषणम् अस्ति। 24 वर्षीयः इत्यर्थः। सर्वान् वेदान् सार्थान् एतानि पदानि द्वितीया विभक्तेः बहुवचनरूपाणि सन्ति। सार्थान् इत्युक्ते अर्थसहितान्, अधीत्य इत्युक्ते अध्ययनं कृत्वा। पितुः इति पितृ इति ऋकारान्तपुल्लिङ्गशब्दस्य षष्ठीविभक्तेः एकवचनस्य रूपं भवति। जनकस्य इत्यर्थः। सकाशं काशेन सहितम् इति विग्रहः। समीपम् इत्यर्थः। आगच्छत् इत्युक्ते आगतवान्। अधुना प्रश्नोत्तराणि पश्यन्तु। श्वेतकेतुः कम् उपेत्य वेदान् अधीतवान्? श्वेतकेतुः आचार्यम् उपेत्य वेदान् अधीतवान्। श्वेतकेतुः किं किम् अधीतवान्? श्वेतकेतुः सर्वान् वेदान् अधीतवान्। कः 24 वर्षः अभवत्? श्वेतकेतुः 24 वर्षः अभवत्। सः वेदान् अधीत्य कुत्र आगच्छत्? सः वेदान् अधीत्य पितुः सकाशम् आगच्छत्। ततः किमभवत् इति अधुना पश्यामः। सः च सर्वश्रेष्ठः अहम् इति मन्यमानः उद्धतस्वभावः अभवत्। सः अर्थात् श्वेतकेतुः चिन्तितवान्, सर्वेषु अहमेव श्रेष्ठः इति। अहं वेदान् जानामि, वेदानाम् अर्थमपि जानामि, अहं विद्वान् अस्मि, अहं श्रेष्ठः अस्मि इति सः गर्वितः अभवत्। एवं चिन्तयन् सः उद्दण्डस्वभावः अभवत्। सर्वश्रेष्ठः इत्युक्ते सर्वोत्तमः। मन्यमानः इत्युक्ते चिन्तयन्। मन्यमान इति अकारान्तपुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनस्य रूपम् अस्ति।
उद्धतस्वभावः इत्युक्ते अहङ्कारी। उद्धतः इत्यत्र उद् इति उपसर्गः हन् धातुः क्तप्रत्ययः अस्ति। अभिमानी इत्यर्थः। मित्राणि, साम्प्रतं प्रश्नोत्तराणि पश्यन्तु। कः उद्धतस्वभावः अभवत्? श्वेतकेतुः उद्धतस्वभावः अभवत्। श्वेतकेतुः किं मन्यमानः उद्धतस्वभावः अभवत्? सर्वश्रेष्ठः अहम् इति मन्यमानः उद्धतस्वभावः अभवत्। श्वेतकेतुः कीदृशः अभवत्? श्वेतकेतुः उद्धतस्वभावः अभवत्। तदा पिता किम् अकरोत् इति अधुना पश्यामः। एवं भूतं पुत्रं दृष्ट्वा पिता उवाच, हे श्वेतकेतो, कः ते उपाध्यायात् अतिशयः प्राप्तः, येन त्वं कुलाननुरूपम् उद्धतः असि? उद्धतस्वभावं पुत्रं दृष्ट्वा पिता उक्तवान्, हे श्वेतकेतो, त्वम् उद्धतः असि। अत्र किं कारणम्? अस्माकं कुले कोऽपि अन्यः जनः उद्धतः नास्ति यथा त्वम्। इदं कुलस्य अनुरूपं न। तव गुरुः तादृशं किं विशिष्टं पाठितवान् इति भावार्थः। अधुना अस्य शब्दार्थान् पश्यामः। एवं भूतम् अर्थात् उद्धतस्वभावं पुत्रम्, दृष्ट्वा इत्युक्ते अवलोक्य, उवाच इत्यत्र वच् धातोः लिट्लकारे प्रथमपुरुषे एकवचनम् अस्ति, अर्थात् उक्तवान् अथवा अवदत् इति। ते अर्थात् तव। उपाध्यायात् इत्यत्र उपाध्याय इति अकारान्तपुल्लिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति, अर्थात् शिक्षकात्। अतिशयः इत्युक्ते अधिकः। प्राप्तः इत्युक्ते लब्धः। येन अर्थात् येन कारणेन। जिस्से इति हिन्द्याम्। त्वम् इत्यत्र युष्मद् इति सर्वनामशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् श्वेतकेतुः। कुलाननुरूपम् अत्र कुल अननुरूपम् इति विच्छेदः। अनुरूपम् इत्युक्ते अनुगुणम्। यत् न अनुरूपम् तत् अननुरूपम्। उद्धतः अर्थात् अभिमानी अथवा उद्दण्डः। मित्राणि, अधुना प्रश्नोत्तराणि पश्यामः। पिता कं दृष्ट्वा उवाच? पिता पुत्रं दृष्ट्वा उवाच। पिता कीदृशं पुत्रं दृष्ट्वा उवाच? पिता उद्धतस्वभावं पुत्रं दृष्ट्वा उवाच। उद्धतस्वभावं पुत्रं दृष्ट्वा पिता किम् उवाच? उद्धतस्वभावं पुत्रं दृष्ट्वा पिता उक्तवान् यत् हे श्वेतकेतो, ते उपाध्यायात् कः अतिशयः प्राप्तः, येन त्वं कुलाननुरूपम् उद्धतः असि इति। अर्थात् त्वम् उद्धतः असि। एतत् अस्माकं कुलस्य कृते योग्यं नास्ति। तव गर्वस्य कारणं किम्? त्वया किमपि विशिष्टं ज्ञानं प्राप्तं वा इति। पिता पुनः वदति, जानासि किम्? तत् येन श्रुतेन अन्यत् अश्रुतम् अपि श्रुतं भवति। अमतं मतम्, अविज्ञातं च विज्ञातं भवति इति। श्वेतकेतोः पिता वदति, किम् त्वं तत् विशिष्टं तत्त्वं जानासि
यस्य श्रवणं भवति चेत् यत् न श्रुतं तदपि श्रुतं भवति, यत् अचिन्तितं तदपि चिन्तितं भवति, यत् न ज्ञातं तदपि ज्ञातं भवति। तादृशं ज्ञानं त्वं जानासि वा इति। मित्राणि, अधुना शब्दार्थान् पश्यन्तु। जानासि इत्यत्र ज्ञाधातुः लट्लकारः मध्यमपुरुषः एकवचनम् अस्ति। जानते हो इति हिन्द्यर्थः। तत् अर्थात् विशिष्टं ज्ञानम्, अर्थात् ब्रह्मतत्त्वम्। येन श्रुतेन अर्थात् यस्य श्रवणेन। अश्रुतम् अर्थात् न श्रुतम्, अंसुना इति हिन्द्यर्थः। अमतम् अर्थात् न मतम् अथवा अचिन्तितम्। अविज्ञातम् इत्युक्ते न विज्ञातम् अथवा अज्ञातम्। मित्राणि, इदानीं प्रश्नोत्तराणि पश्यामः। विशिष्टज्ञानं श्रुतं चेत् अन्यत् अश्रुतं किं भवति? विशिष्टज्ञानं श्रुतं चेत् अन्यत् अश्रुतम् अपि श्रुतं भवति। विशिष्टज्ञानं प्राप्तं चेत् अमतं किं भवति? विशिष्टज्ञानं प्राप्तं चेत् अमतं मतं भवति। विशिष्टज्ञानं प्राप्तं चेत् अविज्ञातं च किं भवति? विशिष्टज्ञानं प्राप्तं चेत् अविज्ञातं च विज्ञातं भवति इति। मित्राणि, अस्माकं विश्वे एकम् अद्भुतं विशिष्टं तत्त्वज्ञानम् अस्ति। तत् ज्ञानं प्राप्नोति चेत् अन्ये सर्वे विषयाः ज्ञाताः भवन्ति। अन्यत् सर्वं ज्ञातुं समर्थाः भवामः। तादृशं तत्त्वज्ञानं श्वेतकेतुः प्राप्तवान् वा इति आरुणिः पृच्छति इति भावार्थः। एतत् अद्भुतं प्रश्नं श्रुत्वा पृच्छति। कथम् इति। इत्युक्तः पिता अधोलिखितदृष्टान्तेन तत्त्वज्ञानं प्रतिपादयति। एनम् आश्चर्यजनकं प्रश्नं श्रुत्वा श्वेतकेतुः पृच्छति, कथम् एतत् सम्भवम्? तादृशं ज्ञानम् अस्ति वा इति। अधुना शब्दार्थान् पश्यन्तु। अद्भुतम् अर्थात् आश्चर्यजनकम्। श्रुत्वा इत्यत्र श्रुधातुः क्त्वा प्रत्ययः वर्तते। श्रवणं कृत्वा इत्यर्थः। पृच्छति इत्यत्र पृच्छधातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। पूछता है इति हिन्द्यर्थः। कथम् इति अव्ययम् अस्ति। केन प्रकारेण इत्यर्थः। अधोलिखितदृष्टान्तेन अर्थात् निम्नलिखितेन प्रसङ्गेन। तत्त्वज्ञानम् इत्युक्ते तत्त्वस्य ज्ञानम् अथवा अतिविशिष्टज्ञानम् इत्यर्थः। प्रतिपादयति इत्यत्र प्रति इति उपसर्गः, पदधातुः, निच् प्रत्ययः, लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। बोधयति अथवा उदाहरणेन व्याख्यां करोति इत्यर्थः। दृष्टान्तः अर्थात् निदर्शनम् अथवा उदाहरणम्। साम्प्रतं प्रश्नोत्तराणि पश्यन्तु। कः पृच्छति? श्वेतकेतुः पृच्छति। किं श्रुत्वा श्वेतकेतुः पृच्छति? प्रश्नं श्रुत्वा श्वेतकेतुः पृच्छति। कीदृशं प्रश्नं श्रुत्वा श्वेतकेतुः पृच्छति? अद्भुतं प्रश्नं श्रुत्वा श्वेतकेतुः पृच्छति। अद्भुतं प्रश्नं श्रुत्वा श्वेतकेतुः किं पृच्छति?
अद्भुतं प्रश्नं श्रुत्वा श्वेतकेतुः पृच्छति कथम् इति। पिता किं प्रतिपादयति? पिता तत्त्वज्ञानं प्रतिपादयति। पिता केन तत्त्वज्ञानं प्रतिपादयति? पिता दृष्टान्तेन तत्त्वज्ञानं प्रतिपादयति। मित्राणि, अधुना एकैकवाक्यं पश्यामः। अत्र प्रथमम् आरुणिः वदति, हे श्वेतकेतो, त्वं न्यग्रोधफलम् आहर। न्यग्रोधफलम् इत्युक्ते वटवृक्षस्य फलम्। आहर इत्यत्र आ इति उपसर्गः, हृधातुः, लोट्लकारः, मध्यमपुरुषः, एकवचनम् अस्ति। आनय इत्यर्थः। श्वेतकेतुः न्यग्रोधफलम् आनीय वदति, इदं भगवन्, अर्थात् इदं न्यग्रोधफलम् आनीतम्। आरुणिः वदति, अत्र किं पश्यसि? अर्थात् फले किमस्ति इति। पश्यसि इत्यत्र दृश् धातुः, मध्यमपुरुषः, एकवचनम् अस्ति। अवलोकयसि इत्यर्थः। श्वेतकेतुः वदति, अणुतराणि इमानि बीजानि। अणुतराणि इत्यत्र अणु इति शब्दः, तरप्रत्ययः, नपुंसकलिङ्गं, प्रथमाविभक्तिः, बहुवचनम् अस्ति। लघु आकारकाणि इत्यर्थः। इमानि इत्यत्र इदम् इति सर्वनामशब्दः, नपुंसकलिङ्गं, प्रथमाविभक्तिः, बहुवचनं वर्तते। एतानि इत्यर्थः। फलस्य अन्तर्भागे बहूनि लघु आकारकाणि बीजानि सन्ति इति वाक्यार्थः। आरुणिः वदति, येषु एकं बीजं भिन्धि। एषु इत्यत्र इदम् इति सर्वनामशब्दः, पुल्लिङ्गं, सप्तमी विभक्तिः, बहुवचनम् अस्ति, अर्थात् बीजेषु। भिन्धि इत्यत्र भिद् धातुः, लोट्लकारः, मध्यमपुरुषः, एकवचनम् अस्ति, अर्थात् भेदनं कुरु। श्वेतकेतुः भित्त्वा वदति, भिन्नम् इति। भिन्नम् इत्यत्र भिद् धातुः, क्तप्रत्ययः, नपुंसकलिङ्गं, प्रथमाविभक्तिः, एकवचनम् अस्ति। विभक्तम् इत्यर्थः। आरुणिः वदति, अत्र किं पश्यसि? श्वेतकेतुः कथयति, न किञ्चन भगवन्, अर्थात् किमपि न पश्यामि श्रेष्ठ। यदा बीजस्य विभजनं कृतं तदा बीजस्य अन्तः किमपि न आसीत्। अतः श्वेतकेतुः वदति, बीजस्य अन्तः किमपि नास्ति इति। इदं श्रुत्वा पिता पुत्रम् उवाच। इदं श्रुत्वा अर्थात् अहं बीजे किमपि न पश्यामि इति श्वेतकेतोः वचनं श्रुत्वा। उवाच इत्युक्ते अकथयत्। हे सौम्य, पश्य, अत्र वटबीजे एव महान् स्थूलः शाखादिमान् न्यग्रोधः वटः उत्पन्नः सन् तिष्ठति। हे सौम्य, पश्य एतत् वटस्य बीजम्। बीजस्य अन्तः किमपि न दृश्यते, परन्तु अस्मिन् बीजे एव स्थूलः शाखादिमान् विशालः न्यग्रोधवृक्षः अस्ति इति भावार्थः। मित्राणि, अधुना शब्दार्थान् पश्यामः। पश्य इत्यत्र दृश् इति धातुः, लोट्लकारः, मध्यमपुरुषः, एकवचनम् अस्ति। अवलोकय इत्यर्थः। वटबीजे इत्यत्र वटबीज इति अकारान्तनपुंसकलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनम् अस्ति। वटबीजस्य अन्तः इत्यर्थः।
स्थूलः अर्थात् विशालः अथवा विस्तृतः। शाखादिमान् शाखापत्रपुष्पादिभिः युक्तः इत्यर्थः। यस्य शाखाफलपत्रपुष्पाणि इत्यादीनि भवन्ति सः शाखादिमान्। अत्र न्यग्रोधवृक्षः शाखादिमान् अस्ति। न्यग्रोधः यस्य शाखाः अधोमुखं गच्छन्ति सः न्यग्रोधः इति। वटवृक्षः इत्यर्थः। सन् इत्यत्र अस् इति धातुः शत्रुप्रत्ययः पुल्लिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति अर्थात् भवन्। तिष्ठति इत्यत्र स्था इति धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। उपस्थितः अस्ति अथवा विद्यते इत्यर्थः। मित्राणि, अधुना प्रश्नोत्तराणां क्रमः। कः तिष्ठति? वटवृक्षः तिष्ठति। वटवृक्षः कथं तिष्ठति? वटवृक्षः उत्पन्नः सन् तिष्ठति। कीदृशः वटवृक्षः उत्पन्नः सन् तिष्ठति? महान् स्थूलः शाखादिमान् वटवृक्षः उत्पन्नः सन् तिष्ठति। उत्पन्नः सन् वटवृक्षः कुत्र तिष्ठति? उत्पन्नः सन् वटवृक्षः वटबीजे तिष्ठति। अग्रे आरुणिः श्वेतकेतुं वदति। एवम् अणिम्नः स्थूलं जगत् उद्भवति। मित्राणि, अधुना शब्दार्थान् पश्यन्तु। एवम् अर्थात् एवं प्रकारेण। यथा वटबीजे महान् स्थूलः शाखादिमान् वटः उत्पन्नः सन् तिष्ठति, तथा एव अणुतः विशालस्य जगतः उत्पत्तिः जायते। अणिम्नः इत्यत्र अणिमन् इति नकारान्तपुल्लिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति। अणुतः इत्यर्थः। स्थूलम् अर्थात् विशालम्। जगत् इति तकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। संसारः इत्यर्थः। उद्भवति इत्यत्र उद् इति उपसर्गः भूधातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। उत्पन्नः भवति इत्यर्थः। अर्थात् अणुः सूक्ष्मः भवति, जगत् स्थूलं भवति। स्थूलस्य प्रपञ्चस्य मूलकारणं सूक्ष्मः अणुः एव इति बोधयति। मित्राणि, अधुना प्रश्नोत्तराणि पश्यामः। जगत् कुतः उद्भवति? जगत् अणिम्नः उद्भवति। अणिम्नः कीदृशं जगत् उद्भवति? अणिम्नः स्थूलं जगत् उद्भवति। तर्हि सः अणुः कः, कुत्र अस्ति इति आरुणिः बोधयति। विश्वसिः, हे सौम्या, स एव आत्मा। अधुना शब्दार्थान् पश्यामः। विश्वसिः इत्यत्र वि इति उपसर्गः श्वस् इति धातुः लोट्लकारः मध्यमपुरुषः एकवचनं वर्तते। विश्वासं कुरु इत्यर्थः। सः अर्थात् अणुतरः अथवा सूक्ष्मतरः अथवा लघुतत्वम्। अर्थात् हे सौम्या, तत् सूक्ष्मरूपमेव आत्मा अस्ति। स एव इत्यत्र सः एव इति विच्छेदः। सः अर्थात् अणुतरं तत्त्वम्। एव इति निश्चयार्थम् अव्ययपदम्। हि इत्यर्थः। आत्मा इति आत्मन् इति नकारान्तपुल्लिङ्गशब्दस्य प्रथमाविभक्तेः एकवचनं वर्तते।
प्राणतत्त्वम् इत्यर्थः। आत्मा एव सर्वस्य संसारस्य सूक्ष्मरूपम् अस्ति। यथा अहमस्मि तथैव सर्वं जगत् अस्ति। यथा मम वेदना भवति तथैव अन्येषाम् अपि वेदना भवति इति चिन्तनीयम्। यथा मम सन्तोषः, दुःखम्, आशादयः, भावनाः सन्ति तथैव अन्येषाम् जनानाम् अपि सन्तोषसुखदुःखादयः भावनाः सन्ति इति चिन्तनीयम्। अतः सर्वैः सह आत्मीयतया व्यवहारः करणीयः। तत् एव सत्। तत् त्वम् असि। शब्दार्थान् पश्यन्तु। तत् इत्युक्ते आत्मतत्त्वम्, चैतन्यम् अथवा परमात्मतत्त्वम्। सत् इत्युक्ते सत्यम् अथवा शाश्वतम्। तत् त्वम् अर्थात् तत् आत्मतत्त्वम् त्वमेव असि। असि इत्यत्र अस् इति धातुः, लट्लकारः, मध्यमपुरुषः, एकवचनम् अस्ति। हो इति हिन्द्यर्थः। अतः परमात्मनः निमित्तम् अन्यत्र अन्वेषणम् न अपेक्षितम्। मित्राणि, अन्ते पाठस्य भावार्थं पश्यामः। यथा लघुबीजः भवति तथा अस्माकं सामर्थ्यम् अपि लघुरूपेण भवति। अस्माकं शक्तिः गूढरूपेण अथवा सुप्तरूपेण भवति। यथा लघुबीजात् महान् वृक्षः उद्भवति तथैव लघुबालकः अपि महापुरुषः भवितुं शक्नोति। अतः अस्माभिः स्वस्य अन्तर्निहितशक्तेः ज्ञानम् अवश्यमेव करणीयम्। तया एव अस्माकं सम्पूर्णं जीवनम् अस्ति। तदेव जगतः मूलकारणम् अस्ति इति। मित्राणि, एतावता अस्माभिः मणिका इति पाठ्यपुस्तकस्य प्रथमः पाठः पठितः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।